मदाहंकारगर्वेण तपो विद्याबलान्विताः संसारकुहरा आवर्ते पतिता घटयन्त्रवत् ध्यानं शृणु महादेवी श्रीगुरो कथयामि ते सर्वसौख्यकरं तद्वत् भुक्तिमुक्तिप्रदायकं श्रीमत्परब्रह्मगुरुं स्मरामि श्रीमत्परब्रह्मगुरुं भजामि श्रीमत्परब्रह्मगुरुं वदामि श्रीमत्परब्रह्मगुरुं नमामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमात्मस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजभोजयुक्तम् योगीन्द्रमीढ्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधचिदानन्दं गुरुं ब्रह्म नमाम्यहं हृदम्बुजे कर्णिकमध्य संस्थे सिंहासने संस्थितदिव्यमूर्तिं ध्यायेद्गुरुं चन्द्रकलाप्रकाशं सच्चित्सुखाभीष्टवरं ददानं श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं त्रिनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं सान्द्रकृपानिधानम् यस्मिन् सृष्टिस्थितिध्वंस निग्रह अनुग्रहात्मकं कृत्यं पञ्चविधं शश्वत् भासते तं गुरुं भजेत न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 ज्ञेयं सर्वं विलाप्येत विशुद्धज्ञानयोगतः ज्ञातृत्वमपि चिन्मात्रे नान्यपन्था द्वितीयकः यावत्तिष्ठति देहोऽसौ तावद्देवी गुरुं स्मरेत् गुरुलोपो न कर्तव्यो निष्ठितोऽप्यद्वये परे ओंकारेण न वक्तव्यं प्राज्ञे शिष्यै कदाचन गुरोरग्रे न वक्तव्यम् असत्यं च कदाचन गुरुं त्वं कृत्य हुं कृत्य गुरुं निर्जित्य वादतः अरण्ये निर्जले घोरे सम्भवेद् ब्रह्मराक्षसः उपभुञ्जीत नो वस्तु गुरो किञ्चिदपि स्वयं दत्तं ग्राह्यं प्रसादेति प्रायो ह्येतन्न लभ्यते पादुकासनशय्यादि गुरुणा यदधिष्ठितं नमस्कुर्वीत तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित् गच्छता पृष्ठतो गच्छेत् गुरुपादौ न लङ्घयेत् नोल्बणं धारये द्वेषं नालङ्कारं स्तदोल्बणां गुरुनिन्दा परं दृष्ट्वा धावयेदवारयेत् स्थानं वा तत्परित्याज्यं जिह्वाच्छेदो क्षमा यदि अप्रियस्य च हास्यस्य नावकाशो गुरो पुरः न नियोगपरं ब्रूयात् गुरोराज्ञां विभावयेत् मुनिभ्यः पन्नगेभ्यश्च
सुरेभ्यः शापतोऽपि वा कालमृत्युभयाद्वापि गुरो रक्षति पार्वती नित्यं ब्रह्म निराकारं येन प्राप्तं स वै गुरुः स शिष्यं प्रापयेत् प्राप्यं दीपो दीपान्तरं यथा गुरो कृपा प्रसादेन ब्रह्मा अहमिति भावयेत् अनेन मुक्तिमार्गेण ह्यात्मज्ञानं प्रकाशयेत् सम्पश्ये श्रीगुरुं शान्तं परमात्मा स्वरूपिणं स्थावरे जङ्गमे चैव सर्वत्र जगतीतले।